वृश्चिके कृत्तिका जातं चतुष्कविशिखामणिं षट्प्रबन्धकृताशार्ङ्गमूर्तिं कलिहमाश्रये कलयामि कलिध्वंसं कविलोकदिवाकरं यस्य गोभिः प्रकाशाभिराविद्यं निहतं तमः या ते कलौ तुरगदेवपथाक्षिवर्षे योऽन्यूनपूर्यमलकार्तिकपञ्चदश्याम् शार्ङ्गांशतो भगवतो जनिराजगेः श्रीनीलसूरिचरणौ शरणं प्रपद्ये श्रीवैष्णवो वसुयुतैकसहस्रभक्तान् सम्भोजयेन्मम पतिः स इति प्रतिज्ञा साङ्गीकृता कुमुदबल्यमरीतु येन श्रीनीलसूरिचरणौ शरणं प्रपद्ये दास्याद्वराद्भगवतोऽपि तदीयदास्यम् मेने परं परमभागवतस्ततोऽभूत् श्रीश्रीनिवास भगवत्परिपूर्णशिष्यः श्रीनीलसूरिचरणौ शरणं प्रपद्ये श्रीवैष्णवेप्सितप्रदेन च दण्डदेन दण्ड्याश्च ताः कुपितचोलनरेशसेना नीताः समं निधनमार्थ च येन यस्य श्रीनीलसूरिचरणौ शरणं प्रपद्ये युद्धे करत्रिशिरसोरिव राघवस्य भद्रेप्सवोऽस्य विबुधाः जनकात्मजेव श्रीवैष्णवाः कुमुदबल्यपि सा बभूवुः श्रीनीलसूरिचरणौ शरणं प्रपद्ये चोलाधिपं युधि विजेत्य धनं समीक्ष्य तस्मै ददौ करधनं वरदेन दत्तम् तेनैव तुष्टमनसा पुनरर्चितो यः श्रीनीलसूरिचरणौ शरणं प्रपद्ये प्राणाबहिर्विहरणाः षडिवास्य शिष्याः रङ्गेश्वरीयजनसेवनमुख्यदीक्षाः चौर्यादिनपि सततं धनमानयन्तः श्रीनीलसूरिचरणौ शरणं प्रपद्ये दोलास्थयात्मप्रिययातुरगाधिरूढः रङ्गेश्वरः स धनि सुन्दरविप्रवेशः येनादयं प्रमुषितः सदय प्रसन्नः श्रीनीलसूरिचरणौ शरणं प्रपद्ये
योक्त्यैकपूगशकलेन च पूगपूर्ण नावोर्ध्वमापहृतजैन सुवर्णमूर्तिः दामोदरेण दययाध्वनिरक्षितो यः श्रीनीलसूरिचरणौ शरणं प्रपद्ये श्रीरङ्गमन्दिरमिदं समकारियेन तत्कारुभिः परगतिं गमितैस्तदोक्ताः भृत्यातृशो निजजनावयमाप्तभृत्याः श्रीनीलसूरिचरणौ शरणं प्रपद्ये हा चिन्तितो न भगवत्कलकालयो मे यात्सोऽपि पूर्ण इति चिन्तनयाकुलात्मा सम्बोधितो भगवतातुलतोष्टिमागात् श्रीनीलसूरिचरणौ शरणं प्रपद्ये स्तोतुं यताध्वनिहरेरुदयस्थलानि भित्त्वा शमन्धरकवीन्द्रकरीन्द्रकुम्भम् रेजे श्रियाद्यममुना समभीष्टुतेन श्रीनीलसूरिचरणौ शरणं प्रपद्ये